मङ्गलश्लोकैः आरम्भं करोमि। वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेतसादासीत् साक्षाद् रामायणात्मना कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम्। गतकक्षायाम् अस्माभिः 11 श्लोकाः पठिताः। ततः अग्रे अनुवर्तयामः। अत्र इदानीं रामस्य भरतस्य च मध्ये संवादः प्रचलति। संवादः इत्युक्ते तत्रापि विशिष्य रामः भरतम् उद्दिश्य वदति। अत्र आरम्भे कुशलप्रश्नान् पृच्छति। तथैव भरतः तथा दूरात् नगरात् अत्र अरण्यं प्रत्यागतः अस्ति इति एतद् दृष्ट्वा रामः चिन्तयति अयोध्यायां किमपि प्रवृत्तं स्यात्, अनिष्टं किमपि सञ्जातं स्यात्। तत्र विशेषरूपेण दशरथः, यतोहि रामः यदा प्रस्थितवान् अयोध्यायाः तदा दशरथस्य स्थितिरपि सम्यक् नासीत् इति सः जानाति। अतः पुत्रशोकेन कदाचित् दशरथस्य काचित् विषमा स्थितिः सञ्जाता स्यात् इत्यपि तस्य शङ्का उत्पन्ना। एतत् सर्वं सः भरतं पृच्छति, भवान् किमर्थम् आगतवान्? तत्र सर्वे कुशलिनः खलु? विशेषरूपेण पिता तु कुशली खलु? पिता जीवति वा न वा इत्यपि साक्षात् पृच्छति। इत्युक्ते तावत्पर्यन्तं तस्य सन्देहः उत्पन्नः आसीत्। तत्र 11 श्लोकाः अस्माभिः पठिताः। 11 श्लोकः आसीत्। कच्चिद् विनयसम्पन्नः कुलपुत्रो बहुश्रुतः अनसूयुरनुद्रष्टा सत्कृतस्ते पुरोहितः। इत्युक्ते आदौ दशरथस्य विषये पृच्छति, ततः परं वसिष्ठस्य विषये गुरोः वसिष्ठस्य विषये पृच्छति, मातॄणां विषये पृच्छति, तिसॄणामपि विषये पृच्छति, ततः परं पुरोहितस्य विषये पृच्छति। सः पुरोहितः वसिष्ठस्य पुत्रः एव। तावत्पर्यन्तं जातं। ततः परं कच्चिदग्निषु ते युक्तो विधिज्ञो मतिमान् ऋजुः हुतं च होष्यमाणं च काले वेदयते तदा। विधिज्ञः इत्युक्ते यः विधिं जानाति सः। इत्युक्ते एतानि नित्यकर्माणि भवन्ति। तत्र विशेषरूपेण गृहस्थैः अग्निहोत्रं क्रियते। तत्र अग्निहोत्रं करणीयं चेत् तत्र अग्निहोत्रस्य तु बहवः नियमाः भवन्ति। तत्र अग्नेः संरक्षणं करणीयम्। अग्निः यथा निर्विण्णः न स्यात् तथा तस्य रक्षणं करणीयम्। तर्हि एतत् सर्वं कर्तुम् अथवा एतस्य निर्वहणं सर्वं कर्तुं यः विधिज्ञः तत्र युक्तः। विधिज्ञः इत्युक्ते यः एतान् विधीन् जानाति तादृशः। यः तत्र युक्तः इत्युक्ते नियुक्तः इति अर्थः, अपॉइंटेड इति। सः कीदृशः? मतिमान्, ऋजुः। ऋजुः इत्युक्ते यस्य स्वभावः अतीव सरलः, तथैव मतिमान्। मतिमान् इत्युक्ते बुद्धिमान्। ऋजुः इत्यस्य वयं यथा स्ट्रेट् फॉर्वर्ड इति वदामः, तस्मिन् अर्थे ऋजुः इति शब्दः अत्र युज्यते। एवञ्च तादृशः कश्चित् एतादृशान् विधीन् निर्वोढुं यः भवता नियुक्तः सः हुतञ्च होष्यमाणञ्च काले वेदयते सदा। सः हुतञ्च होष्यमाणञ्च, हुतं सः वेदयते खलु। तत्र कच्चित् इति आरम्भे यत् अव्ययमस्ति तत्र एवं खलु इति प्रश्नार्थे अस्ति तदव्ययम्। अतः काले वेदयते इत्युक्ते काले वेदयते खलु इति। वेदयते इत्युक्ते जानाति, इत्युक्ते तस्य विषये सः परिशीलनं करोति अथवा
तत् कृतं वा न वा इत्यादिकं सर्वं सः पश्यति खलु इति प्रश्नः अत्र। हुतं वेदयते खलु तथैव होष्यमाणं वेदयते खलु। हुतम् इत्युक्ते तत्र अग्निः हुतः इत्येतत् सः जानाति खलु इत्युक्ते अग्निः हुतो वा न वा। अग्निः हुतः इत्युक्ते तत्र अग्निः हुतः इति अपि कदाचित् वदन्ति। अग्नौ हुतम् इत्यपि वक्तुं शक्यते। तत्र जुहोति इति क्रियापदम्। अग्निं जुहोति अग्नौ जुहोति इति उभयथा अपि वदन्ति। अग्नौ जुहोति इत्युक्ते अग्नौ हवनं कुर्वन्ति, होमं कुर्वन्ति, होमं करोति इत्यर्थः। इत्युक्ते होमः कृतः वा न वा इत्येतत् सः जानाति खलु। तथैव होष्यमाणम् इत्युक्ते कदा हवनं करणीयं, कदा होमः करणीयः इत्येतदपि सः जानाति खलु। इत्यस्य तात्पर्यं किम्? अग्निहोत्रम् इति तादृशः विषयः यः काले भवेत्। अत एव अत्र काले वेदयते सदा इति। इत्युक्ते यस्मिन् काले तत् करणीयं तस्मिन् काले तत् प्रचलति खलु इति अत्र प्रश्नस्य तात्पर्यम्। कच्चिदग्निषुते युक्तो विधिज्ञो मतिमान् ऋजुः हुतं च होष्यमाणं च काले वेदयते सदा। अनन्तरं कच्चिद्देवान् पितॄन् भृत्यान् गुरून् पितृसमानपि वृद्धांश्च तात वैद्यांश्च ब्राह्मणांश्चाभिमन्यसे। एतान् सर्वान् अभिमन्यसे खलु। अभिमन्यसे इत्युक्ते आद्रियते खलु, भवान् आद्रियते खलु इत्युक्ते भवान् एतेषां सर्वेषाम् आदरं करोति खलु इति प्रश्नः। केषां केषां? देवान्। देवानाम् आदरः इत्युक्ते देवानाम् अर्चनम् अथवा देवान् उद्दिश्य प्रतिदिनं यत् तत्र या आहुतिः दातव्या, हविः यत् समर्पणीयं तत् कुर्वन् अस्ति खलु। एवं कृत्वा देवान् तर्पयन् अस्ति खलु, देवान् सन्तोषयन् अस्ति खलु। तथैव पितॄन्, पितॄणां तर्पणम् इत्युक्ते तत्र पैतृकं कार्यं यदस्ति वार्षिकं वा मासिकं वा अथवा प्रतिदिनं यत् दीयते तद्वा क्षम्यताम्, एतेषां द्वारा पितॄन् सन्तोषयन् अस्ति खलु, पितॄणां सन्तृप्तिं जनयन् अस्ति खलु पितॄन्। ततः परं भृत्यान्, भृत्याः इत्युक्ते सेवकाः। सेवकानां सन्तृप्तिः इत्युक्ते काले काले वेतनं दत्वा। तेषां कृते किमपेक्षितं? काले काले वेतनं दातव्यम्। तत्सर्वं भवान् ददत् अस्ति खलु इत्युक्ते वेतनदानेन भृत्यान् सन्तोषयन् अस्ति खलु। अनन्तरं गुरून्, गुरवः इत्युक्ते तत्र ज्येष्ठाः अथवा पूज्याः ये सन्ति, वसिष्ठप्रभृतयः। वसिष्ठः तत्र कुलगुरुः। एवमेव तत्र अन्येपि अन्तर्भवन्ति। इत्युक्ते येभ्यः वयं परामर्शं प्राप्नुमः अथवा येभ्यः ज्ञानं प्राप्नुमः ते एकेपि भवितुमर्हन्ति। तादृशाः ये गुरवः सन्ति तेषाम् आदरं कुर्वन् अस्ति खलु। पितृसमान् अपि इति। पितृसमान् इत्युक्ते पितृभिः समाः पितृसमाः ये केपि भवितुमर्हन्ति। तत्र पितृसमाः इत्युक्ते मातृसमाः इत्यपि अर्थः भवति। यदा पितृसमाः इति उच्यते तदा तत्र मातृसमाः इत्यपि भवति। तत् कथम् इत्युक्ते तत्र माता च पिता च पितरौ इत्युक्ते पितरौ इति यदा उच्यते तदानीं तत्र माता च पिता च इति एवं द्वौ अपि आगच्छतः तत्र।
इदानीं पितृभ्यां समाः इत्युक्ते केचन पित्रा समाः काश्चन मात्रा समाः इत्येवं सन्ति चेत् तर्हि कथं वक्तव्यं? पितृभ्यां समाः इति वक्तव्यं। तत्र समासं कुर्मः चेत् पितृसमाः इत्येव भवति। तत्र प्रातिपदिकं स्वीकृत्य पितृ इति एव प्रातिपदिकं, तत्र पितरौ इत्यत्रापि प्रातिपदिकं पितृ इति, तत् स्वीकृत्य यदि समासं कुर्मः तर्हि पितृसमाः इत्येव। पुनः तत्र समाः इति केवलं पुंलिङ्गे कथम् इत्युक्ते तत्र महिलाः सन्ति चेदपि, महिलाः अपि सन्ति पुरुषाः अपि सन्ति चेत् तत्र एकशेषः, तत्र पुंलिङ्गशब्दः एव शिष्यते इति कारणेन तत्र पितृसमाः इति कथनेन पितृसमाः मातृसमाः इति अर्थद्वयमपि तत्र प्राप्यते। एतत् किमर्थम् अहं वदामि इत्युक्ते केवलं पितृसमाः इति तत्र केवलं पुरुषान् उद्दिश्य एव उच्यते इति, महिलाः मा कुप्यन्तु इति एतत् सर्वं वदन् अस्मि। अस्मिन् गणे महिलाः एव अधिकाः सन्ति इति कारणेन। इदानीं तत्र रामः भरतं पृच्छन् अस्ति, देवान् सन्तोषयन् अस्ति खलु, पितॄन् सन्तोषयन् अस्ति खलु, तथैव गुरून् सन्तोषयन् अस्ति खलु, पुरोहितान् सन्तोषयन् अस्ति खलु इत्येवं रामः भरतं पृच्छन् अस्ति। इदानीं मया काः सन्तोषणीयाः इत्युक्ते इदानीम् अत्र विद्यमानाः महिलाः तु सन्तोषणीयाः एव, मम अन्यथा गतिः नास्ति। अतः एवं रीत्यापि एतस्य शब्दस्य अर्थः भवति इति तेन कारणेन उक्तवान्। अस्तु, पितृसमान् अपि इत्युक्ते एतेषां सर्वेषाम् आदरं कुर्वन् अस्ति खलु इति रामस्य प्रश्नः भरतम् उद्दिश्य। वृद्धान् सर्वासां गणे महिलाः एव प्रायः अधिकं सन्ति। सत्यं सत्यम्। अतः मया इदानीं तत्र यथा महिलाः कुपिताः न भवेयुः तथा मया आन्तं यावत् द्रष्टव्यं भवति। तदर्थं बहु तृप्ता अस्मि। सम्यक् सम्यक्। अनन्तरं वृद्धाः इत्युक्ते ये ये ज्येष्ठाः ते। तत्र वृद्धाः इत्युक्ते पुनः वयोवृद्धाः एव भवेयुः इति नास्ति, ज्ञानवृद्धाः अपि भवितुमर्हन्ति। अनुभववृद्धाः, ज्ञानवृद्धाः, तपोवृद्धाः इत्येवं वृद्धत्वं बहुभिः प्रकारैः भवितुमर्हति। एवञ्च वृद्धान् आद्रियते खलु भवान्, वृद्धान् भवान् अभिमन्यते खलु। वैद्यांश्च, वैद्याः अपि आदर्तव्याः इत्युक्ते ते एव जीवरक्षकाः इति कारणेन, इत्युक्ते विषमपरिस्थितौ ते एव प्राणरक्षकाः इति कारणेन तेपि तेषामपि आदरः कर्तव्यः। ब्राह्मणाः इत्युक्ते आहत्य विद्वांसः इत्यर्थः वस्तुतः। ब्राह्मणः इति शब्दस्य वस्तुतः अर्थः यः ब्रह्म जानाति सः ब्राह्मणः इति। ब्रह्मा इत्यस्य तत्र ब्रह्म इति नपुंसकलिङ्गेऽपि अस्ति, ब्रह्मा इति पुंलिङ्गेऽपि अस्ति। ब्रह्म इति नपुंसकलिङ्गे तत्र उपनिषत्सु प्रतिपाद्यं यत् तत्त्वम् अस्ति परतत्त्वं, तत् ब्रह्म इत्युच्यते। ब्रह्मा इत्यस्य वेदः इत्यपि अर्थः अस्ति। अतः ब्रह्मा वेदं जानाति इत्यस्मिन् अर्थे वक्तव्यं चेत् ब्रह्माणं जानाति इति ब्राह्मणः इति वक्तव्यं। तत् परतत्त्वं यः जानाति सः इत्यर्थे वक्तव्यं चेत् ब्रह्म जानाति सः ब्राह्मणः। यः ब्रह्म जानाति सः ब्राह्मणः इत्युक्ते परतत्त्वं जानाति इत्यर्थः। तथैव यदि वेदं जानाति इत्यर्थे वक्तव्यं चेत् ब्रह्माणं जानाति इति ब्राह्मणः। ब्रह्मा इत्यस्य वेदः इत्यर्थः। एवम् उभयतापि शक्यते वक्तुम्। एतादृशः यः अस्ति सः ब्राह्मणः इति वस्तुतः अर्थः। तेषाम् आदरं कुर्वन् अस्ति खलु इति। इत्युक्ते तात्पर्यम् एतेषां सर्वेषाम् आदरः भवता कर्तव्यः इति एतस्य कथनस्य वस्तुतः तात्पर्यम्।
अनन्तरम् ईश्वस्त्रवरसम्पन्नम् अर्थशास्त्रविशारदम् सुधन्वानमुपाध्यायम् कच्चित् त्वं तात मन्यसे। सुधन्वा इति अन्यः कश्चित् उपाध्यायः। तत्र अस्माकं प्राचीनपरम्परायाम् एवं तत्र बहवः स्तराः भवन्ति। गुरुः, आचार्यः, अध्यापकः, उपाध्यायः इत्येवं तत्र अनेके प्रकाराः सन्ति। गुरुः इति वस्तुतः यः आत्मज्ञानं प्रापयति, स्वयं आत्मज्ञानं अन्यमपि आत्मज्ञानं प्रापयति, अन्यानपि आत्मज्ञानं प्रापयति। इत्युक्ते अन्येपि यथा आत्मज्ञानं प्राप्नुयुः तथा सः मार्गदर्शनं करोति, तावत्पर्यन्तमपि सः नयति शिष्यं, तादृशः गुरुः। तथैव तत्र अन्यः स्तरः भवति आचार्यः इति। आचार्यः इत्यस्य अर्थः सः कदाचित् आत्मज्ञानी भवितुमर्हति, कदाचित् नापि भवितुमर्हति, तत् अनिवार्यं नास्ति। तत्र शास्त्रार्थान् सर्वान् स्वयं ज्ञात्वा यः स्वच्छात्रानपि तत्सर्वं बोधयति, पुनः तत्र शास्त्रे उक्तं सर्वमपि स्वयम् आचरति, यथा छात्राः आचरेयुः तथा करोति इत्येतत् कार्यचतुष्टयं सः करोति चेत् हरि ओम्। न श्रूयते, न श्रूयते। न श्रूयते। Last ज्ञानमूर्ति 2 minutes. महोदय I thought it was my internet issue. Okay. I think he must have got it. Yeah, he got disconnected. Sulpa adhikam zoom karoti va, so that because the letters are so small. On the plus sign, yeah. Dhanyawada. That's good enough. Yeah. Allah. सुधन्वान् उपाध्यायं कश्चित् तात मन्यसे। ईशु हरि ओम्। गतसप्ताहे अनसूयुरनुद्रष्टा इति एकः शब्दमस्ति खलु श्लोके, तस्य विषये वयं पृष्टवन्तः। महोदयस्य उत्तरं किम् आसीत्? किमर्थम् अनुद्रष्टा इति अस्ति? श्लोकः एकादश एकादश श्लोकः अत्रैव उपरि अस्ति खलु। अनसूयुरनुद्रष्टा संस्कृतस्ते पुरोहितः इति, तत्र अनुद्रष्टा तस्य किमपि तृच् प्रत्ययः वा किमपि कर्तृ टैप् दृष्टृ दृष्टृ इति किमपि नास्ति खलु, तद् कथम् इति।
अहं जानामि द्रष्टा द्रष्टा द्रष्टृ इति स्यात् खलु? It is drashtru. Drashtru द्रष्टृ shabdam. Rikaranta ending shabdam. किं भगिनि? Drashtru ऋकारान्त shabdam. Yeah, rikaranta like pitru, kartru, like that. द्रष्टृ, परन्तु तद् द्रष्टा कथं भवति? केन योजनेन भवति? किं प्रत्ययः किमपि जानाति वा? प्रथमा विभक्ति न न न तृच् प्रत्ययः भगिनि. Sorry, I am sorry. It is not like pitru, it is trich pratyaya. Like for kru dhatu, how karta comes, like that for drashtru, it becomes drashta. तृच् प्रत्ययः तद् किं तद्धितः वा किमपि किमपि वदन्ति खलु, तद् कीदृशमिति जानाति वा इति? तृच् प्रत्ययः तद् तद्धितः वा अथवा कृदन्तः वा? अकृदन्ते कीदृश तद् किं तृच् इति प्रत्ययः अन्यप्रत्ययः किम् आगच्छति इति किञ्चित् जानाति चेत् कृपया वदतु. It is a doer actually. Kru dhatu, karta is the doer. Tru, the seer, is drishta. अन्य प्रत्ययः एतादृशं कृदन्तः जानाति वा? केवलं कृ तृ तावदेव वा? सर्वे धातवः तृच् प्रत्ययः भवति. एवं वक्ता वक्ता तत् द्रष्टा is दृश्य तृच् प्रत्यय. दृश् धातु द्रष्टा is तृच् प्रत्यय. But the प्रादिपदिका is दृष्टृ. कर्ता द्रष्टृ खलु? Drashtru eva. द्रष्टृ खलु? maybe. Bhagini, drashtru. द्रष्टृ तदेव कृदन्तस्य तद् कथं भवति? वयं किं चिन्तयामः? यथा भगिनी उक्तवती आ इत्युक्ते किमपि पितृशब्दमिव, पिता यथा भवति तथा वयं चिन्तयामः. धातु प्लस तृच् प्रत्यय. ऋकारान्त शब्दः प्रथमा नास्ति इति भगिनी उक्तवती खलु? कृदन्तः इति उक्तवती. कृदन्तः अपि सुबन्तमेव. सत्यं सत्यं. प्रथमा एकवचनं, द्रष्टा पुल्लिङ्ग प्रथमा एकवचनं. अस्तु, तद् कथं भवति इति. तद्धित affix through taking the feminine. महोदय किमपि लिखितवान् अस्ति. तद्धित affix through taking the feminine. Affixing it. Added a root optionally with in the sense of the agent of a verbal activity, the word so formed having the last vowel acute. Example criteria. For example, karta karakah, harta harakah. Confer, compare, prescribed in the sense of deserving one optionally along with the pot. That is what both are doer. Like karta karakah, both are doer action, but one is a null, another is a trich. Like for pat dhatu, patakah, patitah, patita, like that. अस्तु अस्तु, धन्यवादः भगिनी. Sorry. हरि ओम्. श्रूयते वा इदानीम्? इदानीं श्रूयते.
तत्र तत्र विविधाः स्तराः सन्ति इति अहं यद् उक्तवान्, यदारब्धवान्, तत्र गुरुः इति एकः, ततः परं तत्र आचार्यः इति भवति, ततः परं तत्र उपाध्यायः इति भवति, तथैव प्रवक्ता इत्यपि भवति, एवमेव अध्यापकः इति भवति, एवं तत्र विविधाः स्तराः भवन्ति। तत्र अत्र इदानीम् एकक्षणम् उपाध्यायम् इति पदम् अत्र प्रयुक्तम्। उपाध्यायः इत्युक्ते यः कस्मिंश्चित् विषये बोधयति, इत्युक्ते कामपि विद्यां यः बोधयति सः उपाध्यायः इति उच्यते। सः कीदृशः अस्ति इदानीम् इत्युक्ते इष्वस्त्रवरसम्पन्नः। इषुः इत्युक्ते बाणः इत्यर्थः। अस्त्रम् इति तत्र तस्मिन् काले प्रसिद्धानि यानि अस्त्राणि आसन् तानि, इत्युक्ते सः युद्धं कर्तुमपि शक्नोति, न केवलं सः अध्यापयति अपि तु सः युद्धं कर्तुमपि शक्नोति, तादृशः इष्वस्त्रवरसम्पन्नः। तत्र अस्त्रवरम् इत्युक्ते श्रेष्ठम् अस्त्रम् इति, इत्युक्ते श्रेष्ठैः अस्त्रैः सम्पन्नः, इत्युक्ते यः बाणप्रयोगमपि जानाति अस्त्रप्रयोगमपि जानाति तादृशः। अर्थशास्त्रविशारदः, अर्थशास्त्रमपि जानाति। अर्थशास्त्रम् इत्युक्ते तस्मिन् काले तत्र सम्पूर्णस्य राज्यस्य निर्वहणमपि तत्र अन्तर्गतं। राज्यस्य निर्वहणं, शासनं, अपि च इदानीं वयम् अर्थशास्त्रम् इति यद्वदामः तत् एतत् सर्वमपि तत्र अन्तर्भूतम्। एतत् यः जानाति, एतस्मिन् विषये यः विशारदः, यः पण्डितः अस्ति तादृशः, तादृशं सुधन्वानम् सुधन्वा इति अत्र एतस्य नाम। सुधन्वन् इति तत्र नकारान्तशब्दः, सुधन्वा सुधन्वानौ सुधन्वानः इति। तं सुधन्वानम् उपाध्यायं कच्चित्त्वं तात मन्यसे, इत्युक्ते तस्यापि आदरं भवान् कुर्वन् अस्ति खलु इति। इत्युक्ते एवं सः एकैकस्यापि विषये पृच्छति एवं रीत्या। अनन्तरं कच्चिदात्मसमाः शूराः श्रुतवन्तो जितेन्द्रियाः कुलीनाश्चेङ्गिताज्ञाश्च कृतास्ते तात मन्त्रिणः। मन्त्रिरूपेण अथवा मन्त्रिस्थाने भवान् कं नियोजितवान्? इत्युक्ते तत्रापि पुनः बहवः स्तराः सन्ति। मन्त्रिणः, अमात्याः, सचिवाः इत्येवं रीत्या। तत्र मन्त्रिणः कथं भवेयुः इत्यपि अत्र उच्यते। मन्त्रिस्थाने भवान् कीदृशान् नियोजितवान् अस्ति? आत्मसमाः, तत्र कीदृशाः वस्तुतः भवेयुः इति चेत् आत्मसमाः इत्युक्ते योग्यतायाम् अथवा सामर्थ्ये, प्रभावे भवता समानाः भवेयुः ते। शूराः, ते शूराः भवेयुः। श्रुतवन्तः, श्रुतम् इत्युक्ते शास्त्रम् इत्यर्थः। श्रुतवन्तः इत्युक्ते एतत् अत्र श्रुतवन्तः इति एतत् क्रियापदं नास्ति, इत्युक्ते क्तवतु प्रत्ययान्तं रूपं न, अपि तु मतु प्रत्ययान्तम्। श्रुतम् अस्मिन् अस्ति अथवा श्रुतम् अस्य अस्ति इति श्रुतवान्। यथा बुद्धिमान् इति भवति, यथा धनवान् इति भवति, तथा श्रुतवान् इति।
श्रुतम् इत्युक्ते शास्त्रं तत् अस्मिन् अस्ति इति शास्त्रम् अस्मिन् अस्ति इत्युक्ते शास्त्रम् अयं जानाति इत्यर्थः एवञ्च श्रुतवन्तः इत्युक्ते शास्त्रवेत्तारः शास्त्रविदः जितेन्द्रियाः ते जितेन्द्रियाः अपि स्युः इन्द्रियनिग्रहं कृतवन्तः स्युः कुलीनाः कुलीनाः इत्युक्ते सत्कुलप्रसूताः स्युः उत्तमे कुले जाताः स्युः इङ्गितज्ञाः अन्येषाम् इङ्गितं जानन्तः इङ्गितम् इत्युक्ते अन्यैः यत् चिन्त्यते तत् अन्यैः यत् उच्यते तत् केवलं जानन्ति इति न अन्यैः यत् चिन्त्यते अन्येषां यः भावः अन्येषां यः आशयः तम् आशयम् अपि अवगच्छन्ति तादृशाः भवेयुः तादृशाः त्वया मन्त्रिणः कृताः खलु इति सः पृच्छति अत्र इत्युक्ते तत्र मन्त्रिणः कीदृशाः मन्त्रिणः कर्तव्याः इति अत्र एतेन श्लोकेन वदति प्रथमः गुणः तत्र आत्मसमाः इत्युक्ते यः राजा भवति तत् समानः स्यात् सः द्वितीयं शूरः स्यात् मन्त्री न केवलं तत्र विद्वान् अपि तु सः स्वयं शूरः अपि स्यात् आवश्यकतायां सत्यां युद्धमपि कर्तुं शक्नुयात् शास्त्रवेत्ता अपि स्यात् इन्द्रियनिग्रहं कृतवान् स्यात् इन्द्रियाणाम् उपरि जयं प्राप्तवान् स्यात् सत्कुलप्रसूतः स्यात् अन्येषाम् इङ्गितं ज्ञातवान् स्यात् तादृशाः त्वया मन्त्रिणः कृताः खलु इत्युक्ते तादृशाः एव वस्तुतः मन्त्रिणः कर्तव्याः इति अत्र एवं कृतवान् खलु इत्यस्य तात्पर्यम् एवं वस्तुतः करणीयम् इति सर्वत्रापि अनन्तरं मन्त्रो विजयमूलं हि राज्ञां भवति राघव सुसंवृतो मन्त्रिधुरैः अमात्यैः शास्त्रकोविदैः मन्त्रिधुरैः शास्त्रकोविदैः अमात्यैः सुसंवृतः मन्त्रः राज्ञां विजयमूलं हि राज्ञां विजयमूलं भवति मन्त्रः इत्युक्ते तत्र रहसि कृतः विचारः अथवा रहसि कृतं चिन्तनम् एव मन्त्रः इत्युच्यते इत्युक्ते सभायां सर्वेषां पुरतः न एवं द्वित्रैः अथवा कैश्चिदेव मिलित्वा कृतं यत् चिन्तनं रहसि कृतं यत् चिन्तनं तत् चिन्तनमेव मन्त्रः इत्युक्ते किमपि सीक्रेट् मीटिंग् किमपि कृत्वा यत् तत्र चर्चितं यत् तत्र चिन्तितं तादृशं तादृशः मन्त्रः कीदृशः स्यात् मन्त्रिधुरैः सुसंवृतः शास्त्रकोविदैः मन्त्रिधुरैः अमात्यैः सुसंवृतः इत्युक्ते तैः सह मिलित्वा तैः सह चर्चां कृत्वा कृतः मन्त्रः ते अमात्याः मन्त्रिधुराः स्युः मन्त्रिधुराः इत्युक्ते मन्त्रिप्रमुखाः मन्त्रिधुराः स्युः अर्थात् मन्त्रिप्रमुखाः स्युः ते अमात्याः भवन्ति शास्त्रकोविदाः भवन्ति शास्त्रकोविदाः इत्युक्ते तत्र यस्मिन् विषये चर्चा करणीया यस्मिन् विषये चिन्तनं करणीयं तस्मिन् विषये ते कोविदाः स्युः तस्मिन् विषये ते तत्र वेत्तारः स्युः तादृशैः सह मिलित्वा चर्चां कृत्वा कृतः मन्त्रः कृतं चिन्तनं तत् राज्ञां विजयमूलं भवति राज्ञां विजयस्य कारणीभूतं भवति अतः मन्त्रः तादृशः भवेत् इति अत्र तात्पर्यम् कच्चिन्निद्रावशं नैषि कच्चित् कालेव बुध्यसे कच्चिच्चापररात्रेषु चिन्तयस्यर्थनैपुणम्
कच्चिन् निद्रावशं नैषि कच्चित् काले अवबुध्यसे निद्रावशं न एषि खलु न एषि इत्युक्ते एषि इति एतत् एति इतः यन्ति एषि इतः इथ इत्येवं तत्र इण् गतौ इति यः धातुः अस्ति तस्य धातोः रूपाणि तस्य धातोः मध्यमपुरुषे एकवचनरूपम् गच्छति इत्यर्थः निद्रावशम् एषि इत्युक्ते निद्रावशं गच्छसि इति निद्रावशं न गच्छति खलु इत्युक्ते भवान् निद्रावशं न गच्छति खलु इति इत्युक्ते यदा निद्रा न कर्तव्या तस्मिन् समये निद्रावशं त्वं न गच्छसि खलु अपि च कच्चित् काले अवबुध्यसे कच्चित् काले अवबुध्यसे खलु अवबुध्यसे इत्युक्ते जागर्ति खलु इति जागरणं प्राप्नोति खलु इत्युक्ते काले समुचिते काले भवतः जागरणं भवति खलु जागरितः भवति खलु भवान् इति कच्चिच्च अपररात्रेषु चिन्तयस्यर्थनैपुणम् अपररात्रेषु अपररात्रः इत्युक्ते तत्र रात्रेः प्रायः अन्तिमभागः इत्युक्ते सूर्योदयात् पूर्वतनकालः वयं ब्राह्ममुहूर्तम् इति यद्वदामः सः कालः तस्मिन् काले राजा उत्थाय अर्थशास्त्रस्य अध्ययनं कुर्यात् इत्येवम् अस्ति नियमः चाणक्यस्य अर्थशास्त्रेपि अयं विचारः आगच्छति अयं विचारः तेनापि प्रतिपादितः कथं तत्र कस्यचित् राज्ञः दिनचरी कीदृशी स्यात् प्रातरारभ्य रात्रिपर्यन्तं सः किं किं कुर्यात् प्रातः जागरणानन्तरं रात्रौ निद्रापर्यन्तं सः किं किं कुर्यात् इत्येवं सम्पूर्णं तत्र उक्तं तत्र एवम् उच्यते अपररात्रे इत्युक्ते प्रातःकाले सूर्योदयात् पूर्वं राजा उत्थाय अर्थशास्त्रस्य अध्ययनं कुर्यात् अर्थशास्त्रस्य इति यथा मया तदा उक्तं तत्र एते सर्वेपि विषयाः अन्तर्गताः शासनं तत्र शासनसम्बद्धाः विचाराः तथैव अर्थव्यवहारसम्बद्धाः विषयाः एतत् सर्वं तत्र अन्तर्भूतम् एतद्विषये सः अध्ययनं कुर्यात् तस्य शास्त्रस्य अध्ययनं तेन करणीयं प्रतिदिनम् अध्ययनं करणीयम् इति उच्यते एतद् भवान् कुर्वन् अस्ति खलु इति अर्थनैपुणं चिन्तयसि खलु इत्यस्य सः अर्थः तत्र अपररात्रः इति पुंलिङ्गे भवति यद्यपि रात्रिशब्दः इकारान्तस्त्रीलिङ्गशब्दः तथापि अत्र यदा मध्यशब्देन सह पूर्वशब्देन सह अपरशब्देन सह एतस्य प्रयोगः क्रियते तदा अकारान्तपुंलिङ्गशब्दः भवति एषः अत एव मध्यरात्रः इति वक्तव्यं वस्तुतः पूर्वरात्रः मध्यरात्रः अपररात्रः तथैव अर्धरात्रः इति तत्र प्रयोगः अनन्तरं कच्चिन्मन्त्रयसे नैकः कच्चिन्न बहुभिः सह कच्चित्ते मन्त्रितो मन्त्रो राष्ट्रं न परिधावति अत्र मन्त्रस्य विषये अतीव तस्य अतीव प्रामुख्यं दत्वा सः तद्विषये वदति तत्र कथं करणीयं किं करणीयम् इति कच्चिन् मन्त्रयसे नैकः न एकः मन्त्रयसे खलु इत्युक्ते एकः एव चिन्तनं भवान् न करोति खलु इत्युक्ते मुख्येषु विषयेषु प्रमुखाः ये विषयाः सन्ति तत्र भवान् एकाकी एव चिन्तयित्वा निर्णयं न स्वीकरोति खलु इति अत्र प्रश्नस्य तात्पर्यम् किमर्थं तत्र सर्वदापि बहुभिः सह मिलित्वा चिन्तनं करणीयं किन्तु बहुभिः सह इत्युक्ते तत्र अत्यधिकाः जनाः अपि न भवेयुः तदपि उच्यते तत्र
कच्चिन्न बहुभिः सह तथैव बहुभिः सह अपि मन्त्रं न करोति खलु इत्युक्ते अल्पाः जनाः भवेयुः एकाकिना मन्त्रः न कर्तव्यः मन्त्रः इत्युक्ते एकाकिना कोऽपि निर्णयः न स्वीकरणीयः अथवा निर्णयात् पूर्वम् एकाकी एव चिन्तनं न कुर्यात् तथैव बहुभिः सह अपि चिन्तनं न कुर्यात् अत्यल्पाः जनाः भवेयुः केचन एव जनाः तत्र भवेयुः तथा मन्त्रः कर्तव्यः कच्चित्ते मन्त्रो राष्ट्रं न परिधावति भवता मन्त्रितः यः मन्त्रः अस्ति इत्युक्ते भवता रहसि कृतं यत् चिन्तनमस्ति तत् राष्ट्रं न परिधावति खलु इत्युक्ते तत् पब्लिक् न भवति खलु इति तत् सर्वैरपि न ज्ञायते खलु यतोहि सर्वैः ज्ञातं चेत् तत् फलं न ददाति राजा तस्य क्रियान्वयनं कर्तुं न शक्नोति अर्थात् इम्प्लिमेण्ट् कर्तुं न शक्नोति क्रियान्वयनं कर्तुं न शक्नोति तेन कारणेन यः मन्त्रः कृतः तत् सर्वैः न ज्ञातव्यं सः यत् करोति ततः परं तत् सर्वैः ज्ञातव्यम् एतत् सर्वं भवान् सावधानं पश्यति खलु इति अत्र प्रश्नस्य तात्पर्यम् इत्युक्ते भवान् यत् करोति ततः पूर्वमेव भवता यः मन्त्रः कृतः तं मन्त्रं सर्वे देशे सर्वे न जानन्ति खलु इति कच्चिदर्थं विनिश्चित्य लघुमूलं महोदयं क्षिप्रमारभसे कर्म न दीर्घयसि राघव पुनः सः वदति क्षम्यतां कच्चिदर्थं विनिश्चित्य अर्थं विनिश्चित्य इत्युक्ते अर्थः इत्युक्ते तत्र किमपि यत्किमपि कार्यं तत् विनिश्चित्य तत् करणीयम् इति निश्चित्य किन्तु तत् कीदृशं लघुमूलम् इत्युक्ते तत्र करणीयं कार्यम् अधिकं नास्ति अथवा तत्र लघुमूलम् इत्यस्य तत्र व्ययः अत्यल्पः इत्युक्ते कापि योजना अस्ति इति चिन्तयामः तस्याः योजनायाः कृते यः व्ययः भवति तस्यां योजनायां यः व्ययः भवति सः व्ययः अत्यल्पः किन्तु तस्याः योजनायाः परिणामः अत्यधिकः इत्येवं रीत्या योजना कर्तव्या योजना इत्युक्ते इदानीं वयं पालिसी इति यद्वदामः अथवा यत्किमपि स्कीम् इति यद्वदामः तादृशं तत्र तस्य मूलं लघु मूलम् इत्युक्ते अत्र तात्पर्यं तदर्थं विनियोक्तव्यं यत् धनम् अथवा तदर्थं यः व्ययः भवति सः अल्पः भवति किन्तु तया योजनया प्राप्यमाणः परिणामः अथवा प्राप्यमाणं फलं महत् भवति महोदयम् उदयः इत्युक्ते तत्र फलम् इत्यर्थः महोदयः महान् उदयः यस्य सः महोदयः इत्युक्ते यः अर्थः अस्माभिः चिन्त्यते अथवा कर्तुमिष्यते सः अर्थः लघुमूलः भवेत् महोदयश्च भवेत् तादृशं करोति खलु अपि च क्षिप्रम् आरभसे कर्म न दीर्घयसि राघव अत्र राघव इति यद्यपि राघवः इति शब्दः रामे एव प्रसिद्धः राममुद्दिश्य एव अयं शब्दः अधिकतया प्रयुज्यते किन्तु अत्र रामः एतस्य शब्दस्य प्रयोगं भरतमुद्दिश्य करोति यतोहि इदानीं भरतः राजा इति मत्वा एवं वदन् अस्ति क्षिप्रम् आरभसे कर्म यत्किमपि कर्म कर्तव्यं तत् क्षिप्रम् आरभसे खलु इत्युक्ते तस्य कर्मणः आरम्भम् अतीव शीघ्रं करोति खलु न दीर्घयसि तत्र विलम्बं न करोति खलु तत्र तदर्थं संस्कृते अन्यदेकं पदमस्ति दीर्घसूत्रता इति इत्युक्ते अतीव कार्यस्य आरम्भं कर्तुमेव अतीव कश्चित् कार्यस्य आरम्भे एव विलम्बं करोति अतीव विलम्बेन कार्यस्य आरम्भं करोति
तादृशं न करोति खलु, यत् करणीयं तत् शीघ्रमेव करोति खलु इति अत्र सः पृच्छति। कच्चिदर्थं विनिश्चित्य लघुमूलं महोदयं क्षिप्रमारभसे कर्म न दीर्घयसि राघव। अनन्तरं कच्चिन्नु सुकृतान्येव कृतरूपाणि वा पुनः विदुस्ते सर्वकार्याणि न कर्तव्यानि पार्थिवाः। पार्थिवाः पार्थिवाः इत्युक्ते अत्र अन्ये राजानः, सुकृतानि अथवा कृतरूपाणि वा। तत्र कृतरूपाणि इत्यस्य अत्र प्रारम्भविषयीभूतानि इत्यर्थः दत्तः। कृतरूपाणि इत्युक्ते आरब्धानि इत्यर्थः। अत्र प्रारम्भविषयीभूतानि इत्येवम् अर्थः व्याख्याने दत्तः। प्रारम्भविषयीभूतः इत्युक्ते प्रारब्धः इत्यर्थः। इत्युक्ते कृतरूपम् इत्यस्य तर्हि आरब्धं प्रारब्धम् इत्यर्थः। सुकृतम् इत्युक्ते सम्यक् कृतम् इत्यर्थः। इत्युक्ते कार्यं द्विधा भवितुमर्हति, एकं तु सम्यक् कृतम् अथवा आरब्धम्। तत् सम्यक् कृतं वा न वा इति न ज्ञायते, किन्तु आरब्धमस्ति। अतः कार्यस्य उभयथा स्थितिः, एतयोः द्वयोर्मध्ये कापि एका स्थितिः भवेत्। कार्यस्य न्यूनातिन्यूनम् आरम्भो वा कर्तव्यः, कार्यं सुष्ठु सम्पादनीयम्, एतत्तु अत्यन्तं मुख्यं। न्यूनातिन्यूनं तस्य समीचीनः आरम्भो वा कर्तव्यः। एतद् भवान् कुर्वन्नस्ति खलु। विदुस्ते सर्वकार्याणि न कर्तव्यानि पार्थिवाः इत्युक्ते भवता यत् कार्यं करणीयमस्ति, यत् कार्यं भवान् कर्तुम् इच्छति तत् पार्थिवाः न विदुः खलु। पार्थिवाः इत्युक्ते अन्ये राजानः, विशेषरूपेण प्रतिवेशिनः राजानः। इत्युक्ते सर्वैः एतत् न ज्ञातव्यम्। अतः ते न विदुः खलु, ते न जानन्ति खलु भवता यत् कर्तुमिष्यते तत् कार्यं किम् इति अन्ये न जानन्ति खलु। इत्युक्ते यदा क्रियते तदानीं सर्वैः ज्ञातव्यं, ततः पूर्वमेव सर्वैः न ज्ञातव्यम् इति अयम् आशयः अत्र। इत्येवं राजनीतिं बोधयति। अत्र प्रश्नाः सन्ति चेत् भवन्तः प्रष्टुमर्हन्ति। अत्र 20 श्लोकाः सम्पन्नाः। महोदय प्रश्नाः सन्ति? हा 15th कश्चिदात्मसमाः शूराः एकक्षणं कश्चिदात्मस वदतु। तत्र ते अस्ति खलु, कृतास्ते तात मन्त्रिणः। सत्यं। तत् ते त्वया अस्ति खलु। कुत्र वदतु। कृतास्ते तात मन्त्रिणः। सत्यम्। आम्। ते अर्थः अस्ति त्वया। न अत्र वस्तुतः ते इति मन्त्रिणः इत्यनेन अत्र सम्बन्धं प्राप्नोति। किमर्थमित्युक्ते तत्र ते इति एकं तु चतुर्थी विभक्तौ,
द्वितीयं षष्ठी विभक्तौ प्रयुज्यते। त्वया इत्यस्य ते इति आदेशः न भवति वस्तुतः। त्वं युवां यूयं त्वां त्वा युवां वां युष्मान् वः त्वया युवाभ्यां युष्माभिः तुभ्यं ते युवाभ्यां वां युष्मभ्यं वः त्वत् युवाभ्यां युष्मत् तव ते युवाभ्यां तव ते युवयोः युष्माकं युष्माकं वः वः इत्यपि तत्र अस्ति। अपि च तत्रापि तव ते युवाभ्यां वां युष्मभ्यं वः तत्रापि वः इत्यस्ति। त्वयि युवयोः युष्मासु आहत्य तत्र त्वया इत्यत्र ते इति वस्तुतः न भवति। तत्र कृताः अस्ति खलु सत्यं। कर्ता अस्ति तृतीया विभक्ति कृत् प्रत्यय कृदन्त अस्ति खलु कृताः इति सत्यं। कृताः इति तत्र कर्मणि क्तप्रत्ययः न। अत्र इदानीं कर्तृपदं न प्रयुक्तं। न प्रयुक्तम् अस्तु ते मन्त्रिणः कृताः खलु। अत्र ते इत्यपि ते इति मन्त्रिणः इति एतद्द्वयमपि कर्म एव। अस्तु इत्युक्ते उद्देश्यविधेयभावापन्ने द्वे कर्मणि एते। अतः अत्र कर्तृपदस्य प्रयोगः न कृतः। कर्तृपदं त्वया इति कर्तृपदम् अत्र अध्याहर्तव्यं तावदेव। अस्तु अतः ते इति ते मन्त्रिणः कृताः खलु इति। अस्तु तत्र अष्टदशे श्लोके परिधावति इति अस्ति। तत् अर्थः किं परिधावति इति? परिधावति इत्युक्ते तस्य प्रचारः न भवति खलु इति, न प्रचरति खलु इति। प्रचरतु अस्तु। परिधावनम् इत्युक्ते प्रचारः अत्र। इत्युक्ते तत् न भवेत् इति उच्यते। इत्युक्ते यः मन्त्रः कृतः, यत् रहस्यचिन्तनं कृतं तत् सर्वैः न ज्ञातव्यं, पब्लिक् न भवेत् इति तात्पर्यम्। अतः अत्र परिधावनम् इत्यस्य प्रचारः इत्यर्थः। न परिधावति खलु इत्युक्ते तस्य प्रचारः न भवति खलु इति। अत्र मूलः धातु धावति धाव् एव वा? आमामां तत्र क्रियापदं तदेव धावति इत्येव। स एव धातुः तदेव क्रियापदं परि इत्युपसर्गः। नमस्ते महोदय। नमस्ते। अनुषज्यते परिष्वजते तादृशानां पदानां औपदेशिकधातौ यः शकारः अस्ति तदेव तिष्ठति वा? यथा लटि तु सज्जते स्वजते तथा भवन्ति, धात्वादेः शः सः इति सूत्रं कार्यं न करोति वा? उपसर्गस्य कारणेन न तत्र सत्यम्। उपसर्गस्य योजने सति तत्र शकारः एव भवति। तत्रापि सर्वेषां न। तत्र उकारान्तम् इकारान्तञ्च अथवा उकारान्ताः इकारान्ताश्च ये उपसर्गाः तेषां प्रयोगे तत्र मूलधातौ यदि शकारः अस्ति तर्हि तस्मिन् क्रियापदेपि शकारः एव भवति। यथा अनुष्ठानम् इति वदामः। सत्यं सत्यम्। उकारान्ताः उपसर्गाः अथवा इकारान्ताः उपसर्गाः यदा भवन्ति तदा। अत्र पुनः रेपः भवेत् शकारः भवेत् इति तथा नास्ति। इत्युक्ते उपसर्गे रेफः भवेत् इति नियमः नास्ति। यथा इदानीं सज्जति इति अस्ति, प्र इत्यस्ति चेत् क्षम्यतां प्र इत्यस्ति चेत् प्रसज्जति प्रसज्जति इत्येव भवति। अर्थः यः कोऽपि भवतु। तथैव परा इत्यस्ति, तत्रापि रेपः अस्ति, तथापि तत्र परा सज्जति इत्येव भवेत्। किन्तु
परि इत्यस्ति चेत् परिषज्जति इति भवति। तदपेक्षया इतोपि सरलमेकं स्वीकुर्मः। सीदति इति अस्ति क्रियापदम्। तत्रापि इकारान्तम् उकारान्तं वा वयं स्वीकुर्मः। विषीदति तत्र षकारः भवति, यतोहि तत्र सीदति इत्यत्र षद्ल इति धातुः, इत्युक्ते धातौ षकारः अस्ति। तस्य प्रयोगं यदा वयं कुर्मः केवलस्य क्रियापदस्य प्रयोगे षकारः न भवति, तत्र तु सकारः एव। सीदति, सेत्स्यति, सेत्स्यति वा किं तत्र भविष्यत्काले आहति तत्रापि सकारः एव भवति। सन्नः क्तप्रत्ययन्तं रूपम्। किन्तु यदा इकारान्तः उपसर्गः स्वीक्रियते अथवा उकारान्तः उपसर्गः तत्र स्वीक्रियते, इत्युक्ते तैः उपसर्गैः सह यदा एतस्य क्रियापदस्य प्रयोगः भवति तदा षकारः भवति। विषीदति, निषीदति, परिषीदति, तस्य कोऽपि अर्थः अस्ति चेत्, अर्थः कः इति मा पृच्छन्तु, कोऽपि अर्थः भवितुमर्हति। अनुषीदति इत्यादि। किन्तु प्र इत्यस्ति चेत् प्रसीदति इत्येव, तत्र सकारः एव। तत्र रेपः अस्ति इति कृत्वा षकारः, इत्युक्ते तत्र रेपस्य कोऽपि सम्बन्धः नास्ति। णत्वप्रसङ्गे वयं यथा रेपः अस्ति चेत् णत्वम् इति यथा चिन्तयामः तथा अत्र चिन्तनीयं नास्ति। उपसर्गे अन्ते इकारः अथवा उकारः भवेत्। Even sah dhatu vishahya सत्यं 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 sah dhatu. So ई उ उपसर्गान्ते भवति चेत् षकारः भवति। ओके, सत्यं सत्यं। कुत्र कस्य धातोः यदि धातोः आरम्भे षकारः अस्ति चेत्, यतोहि सीदति इत्यत्र धातुः षद्ल इति धातुः, सज्जति इत्यत्र षज्ज इति धातुः। एवम् अतः धातौ षकारः स्यात्। अन्यत् किमपि? मन्त्रिणः सचिवः अमात्यानां मध्ये भेदः तत्र किमस्ति? तत्तु मयापि ज्ञातव्यं किम् इति। तत् ज्ञातव्यं चेत् मया पुनरेकवारम् अर्थशास्त्रं पठनीयम्। इत्युक्ते यत् अहं पठितवान् तदपि इदानीं विस्मृतवान्। इत्युक्ते अर्थशास्त्रम् इत्युक्ते चाणक्यस्य अर्थशास्त्रम्। एतस्य भेदाः तत्र उक्ताः वस्तुतः, किन्तु अहं न स्मरामि इदानीं। Some are consultants, some are administrative, some deal with Sachivaha, I think deal with administrative this thing. Mantrinaha are consultants, or means they give suggestions to advice to Raja in politics and finance matters. Amatya something I forgot. अमां तिष्ठति इति अमात्यः खलु? तत्र इदानीम् अहं तत्र तेषां वास्तविकः भेदः कः इति अज्ञात्वा किमपि वक्तुं न शक्नोमि। अस्तु, एतत् सर्वं ब्रश् अप् कर्तुमेव अहं तत्र अर्थशास्त्रे अहं पश्यामि। तत्र तु एषः भेदः तु उक्तः इति अहं जानामि, कदाचित् अहं दृष्टवान् अपि, किन्तु इदानीं न स्मरामि। अहं एतं भेदं तत्र दृष्ट्वा वदामि। अस्तु अस्तु महोदय। वस्तुतः महोदय इति शब्दः किमर्थं वयम् उपयोगं कुर्मः? महान् उदयः यस्य सः। सत्यं, महान् उदयः यस्य सः इत्युक्ते, परन्तु अन्येषाम् इदानीं सम्बोधनं भवन्तं कुर्मः चेत् तदा महोदयः इति किमर्थं वदामः? न, तत्र तु तस्य स्वभावानुगुणमेव अयं शब्दः। उदयः इति शब्दस्य तत्र प्रभावः अथवा फलम् अथवा
गुणः यत्किमपि तत्र उदयः इति शब्दस्य यः कोऽपि अर्थः स्वीकर्तुं शक्यते। विशेषरूपेण तस्य प्रभावः, तस्य सामर्थ्यं, तस्य योग्यता एतस्मिन् अर्थे उदयः इति शब्दं स्वीकृत्य तादृशः महान् उदयः यस्य अस्ति सः महोदयः। अस्तु महोदय, सम्यक् ज्ञातवती, धन्यवादः। महानुभावः अपि एकः अस्ति। महानुभावः, तत्रापि महान् अनुभवः यस्य सः महानुभावः। अनुभावः इत्यस्यापि तत्र प्रभावः, सामर्थ्यं, योग्यता इति ते एव अर्थाः। तत्रापि अनुभावः इत्यस्यापि ते एव अर्थाः। अस्तु। कश्चित् अनन्तरं कच्चित्, द्वयोर्मध्ये भेदः किञ्चित् विवरणं करोति वा? तत्र कश्चित् इत्यत्र शकारः अस्ति, कच्चित् इत्यत्र चकारः अस्ति इत्येव भेदः। इत्युक्ते शब्ददृष्ट्या अयं भेदः, अर्थदृष्ट्या तु कश्चित् इति कः इति पुंलिङ्गे प्रथमान्तं यत् रूपमस्ति तेन सह चित् इति अव्ययस्य प्रयोगः क्रियते। चित् इति तत्र अव्ययं, न तु प्रत्ययः। चित् चन इत्येतद्वयमपि अव्ययमस्ति। तत्र कः इति पुंलिङ्गे प्रथमान्तं यत् रूपं तेन सह तस्य प्रयोगं कुर्मः चेत् कश्चित् इति रूपं भवति। कश्चित् इत्युक्ते अभिज्ञातः कः इत्यर्थः। तस्य साक्षादर्थः वक्तव्यः चेत् अभिज्ञातः कः इति। इत्युक्ते somebody इति वयम् आङ्ग्लभाषायां वदामः खलु। कः इति न ज्ञायते, तस्मिन् सन्दर्भे कश्चित् इति प्रयोगः क्रियते। कश्चित्, कश्चन इति। कच्चित् इति एतद् अव्ययम्, एषः निपातः। निपातः इत्युक्ते ययोः कयोः चित् शब्दयोः योजनेन कच्चित् इति अव्ययं निष्पन्नम् इति न। निपातितम् अव्ययम् एतत्। तस्य अर्थः खलु इति। वयं खलु इत्यस्य प्रयोगं कुर्मः खलु। आगच्छति खलु, जानाति खलु इत्यत्र। खलु इत्यस्मिन् अर्थे कच्चित् इति एतस्य अव्ययस्य प्रयोगः कृतः अत्र सर्वत्रापि। जानाति खलु, जानाति कच्चित्। सामान्यतः तत्र कच्चित् इत्यस्य पूर्वं प्रयोगः क्रियते, अत्र सर्वत्रापि तथैव प्रयोगः कृतः। कच्चित् जानाति इत्युक्ते जानाति खलु इति। एषः अर्थभेदः। एवं कःचित् कश्चित् एव भवति। सत्यं सत्यं। कः चित् इत्यत्र कश्चित् इत्येव। कःचित् पुनः कच्चिन् इत्येव। कः चन, कः चन, कश्चन। न, तत्रापि कच्चित् एव अहं वदन्ती अस्मि। कःचित् पुनः कच्चित् एव। न कः चित् इत्यस्ति चेत् तत्र विसर्गस्य स्थाने सकारः, तस्य पुनः शत्वं शकारः, कश्चित् इति भवति तत्र। परन्तु अत्र 18 श्लोकसङ्ख्या, तत्र तु कच्चित्ते मन्त्रितो इत्येव अस्ति खलु। सत्यं। तत्रापि कच्चित् इति खलु खलु इत्यर्थेव प्रयोगः। अस्तु, कच्चित्ते कश्चित्। 18 18 मन्त्रितो मन्त्रः। तत्रापि कच्चित् न, कच्चित् इति मन्त्रि तत्र मन्त्रः इत्यस्य विशेषणं न भवती तथा चिन्तितवती स्यात्। कच्चित् मन्त्रः इति भवती तथा चिन्तितवती स्यात्, तथा कोऽपि सम्बन्धः नास्ति। मन्त्रितः मन्त्रः राष्ट्रं न परिधावति कच्चित् इत्येवं तस्य।
अस्तु तत्र अस्तु कच्चित् कच्चित् इत्यस्य मन्त्रः इत्यनेन कोऽपि सम्बन्धः नास्ति। अस्तु अस्तु महोदय। अन्यत् मम तु चिन्ता नास्ति, भवन्तः यावदपि प्रष्टुं शक्नुवन्ति। प्रश्नं न, प्रति पद्ये प्रति श्लोके कच्चित् अस्ति, षोडश श्लोके कच्चित् नास्ति। तत्तु अनिवार्यं नास्ति तत्र। न न, जस्ट ऑब्जर्वेशन। एतस्य पुस्तकस्य इत्युक्ते अस्माकं समीपे यदस्ति तद् वाल्मीकिरामायणं गीता प्रेस् गोरख्पुर् द्वारस्य मुद्रितं तदस्ति। एतत् सर्वम् एतदपि गोरख्पुर् प्रेस् द्वारा एव मुद्रितम् अस्ति वा पुस्तकम्? एतत् प्रायः तिलकशिरोमणि भूषणेति टीकात्रयोनोपपुस्तकम्। That is three teekas. अस्तु, एतत् पुस्तकं किम् इति तत्र केन मुद्रितं केन प्रकाशितम् इति अहं दृष्ट्वा वदिष्यामि। अस्तु महोदय, एतद् केवलम् इदानीं PDF पब्लिकेशन्स्, परिमल पब्लिकेशन्स् अस्ति। एवं वा? अस्तु, यतोहि इदानीं तत् पुस्तकं मम हस्ते नास्ति, तेन कारणेन अहम् इदानीम् अहं फोटो अहं प्रेषयामि। प्रेषयतु। अस्तु अस्तु। परिमल पब्लिकेशन् त्रिलोकशिरोमणि। त्रिलोकशिरोमणि and भूषण। किन्तु तत्र रामायणस्य प्रसिद्धानि 4 व्याख्यानानि इति वदन्ति। एकं तिलकव्याख्यानम्, अपरमेकं कतकव्याख्यानम् इति अस्ति, तृतीयं गोविन्दराजीयम् इति अस्ति, चतुर्थम् आनन्दतीर्थीयम् इति अस्ति। एतानि 4 व्याख्यानानि प्रसिद्धानि इति वदन्ति सामान्यतः विद्वांसः। एतेषु 4 यत्किमपि व्याख्यानं प्राप्तं चेत् स्वीकुर्वन्तु। यदि व्याख्यानचतुष्टययुक्तम् इत्युक्ते भवद्भिः पब्लिकेशन् इत्यादि द्रष्टव्यं नास्ति, आहत्य एतेन व्याख्यानेन सहितं पुस्तकं रामायणस्य यत्किमपि मुद्रणं प्राप्तं चेत् तत् स्वीकर्तुं शक्नुवन्ति। कदाचित् एतानि 4 अपि व्याख्यानानि सन्ति चेत् अत्युत्कृष्टम्। अहं न दृष्टवान् एकस्मिन्नेव पुस्तके 4 अपि व्याख्यानानि। कदाचित् तादृशानि अपि पुस्तकानि मुद्रितवन्तः स्युः। अहं व्याख्यानानां नामानि वदामि। एकं तु तिलकव्याख्यानं, द्वितीयं कतकव्याख्यानं, तृतीयं गोविन्दराजीयं, गोविन्दराजः इति कश्चित् सः लिखितवान्, अतः गोविन्दराजीयम् इति तस्य व्याख्यानस्य नाम। चतुर्थम् आनन्दतीर्थीयम् इति, आनन्दतीर्थेन रचितम्, अतः आनन्दतीर्थीयम्। इत्येतेषु 4 किमपि एकं मध्वाचार्येण। तत् आनन्दतीर्थीय मध्वाचार्याणामेव वा? तस्य नाम एव खलु तद्? भगिनी, आम्, आनन्दतीर्थस्य नामधेयः मध्वाचार्यः। एवं चतुर्भिः तत्र 4 अपि व्याख्यानानि यत्र सन्ति तादृशमपि स्वीकर्तुं शक्नुवन्ति, अथवा यत्किमपि समीचीनमेव। संस्कृतव्याख्यानयुक्तम् अपेक्षितं चेत् एवं 4 व्याख्यानानि सन्ति। अन्यथा अस्माकं पठनार्थम् अत्र केवलं श्लोकाः सन्ति चेदपि पर्याप्तम्। सत्यं, परन्तु एतद् किं पदविभागम् अथवा किम् अन्वयानुगुणं तथा किमपि रचितं पुस्तकम् अस्ति वा नास्ति इति चिन्तयामि। अस्ति वा? तथा तु सम्पूर्णस्य रामायणस्य केनापि न लिखितम्।
तदेव अस्तु तत्र तु रामायणस्य कमपि एकं भागं स्वीकृत्य कोऽपि लिखितवान् स्यात् यथा इदानीं प्रायः सर्वेपि तत्र रामायणस्य प्रथमः सर्गः यः अस्ति संक्षेपरामायणम् इति यत् प्रसिद्धमस्ति शतश्लोकी प्रसिद्धम् तत् पुस्तकमेव अस्ति खलु तावदेव कृतं संस्कृतसंस्थानस्य सत्यं सम्पूर्णस्य रामायणस्य तथा न कृतं किमर्थम् इत्युक्ते रामायणस्य भाषा तु सरला अस्ति इति एकः विषयः अतः तत्र अन्वये कोऽपि क्लेशः नास्ति इदानीम् अत्र एतेषु श्लोकेष्वपि एवमेव वयम् एकं सर्गम् अर्थसहितम् अन्वयसहितम् अथवा तत्र येन क्रमेण वाल्मीकिः सर्वत्र अन्वयं करोति तत् कथम् इति एकवारं वयं जानीमः चेत् स्वयमेव वयं पठित्वा ज्ञातुं शक्नुमः सत्यं महोदय तत्र श्लोकेषु वाक्यरचनायां कोऽपि क्लेशः पुस्तकम् अस्ति महोदय गीता प्रेस् पुस्तकम् अस्ति अन्वयार्थ शब्दार्थं सर्वमपि अस्ति एवं वा गीता प्रेस् पूर्णमस्ति रामायणस्य अन्वयार्थ पदविभागम् अन्वयानुसारार्थं तात्पर्यं सर्वेपि अस्ति कति वाल्यूम्स् 2 or 3 volumes they are संस्कृतेनैव अस्ति वा संस्कृतेनैव अस्ति एवं other languages also available अन्वयानुसार everything is there in Gorakhpur Geeta Press तुलजा भगिनी भवती तस्य विस्तराणि पुटानि फोटो स्वीकृत्य प्रेषयितुं शक्नोति वा मम I don't have it I have seen it अस्तु न इत्युक्ते तस्य स्वरूपं कीदृशं स्यात् इति कन्नड कन्नडे श्लोकस्य अर्थमेव अस्ति खलु अन्वयानुसारमपि अस्ति वा इति अन्वयानुसारमपि अस्ति एवम् अस्तु I see and let you know अस्तु अस्तु तद् कन्नडेन अस्ति चेदपि किञ्चित् प्रेषयतु पश्यामः all the languages are there Gorakhpur Press Kannada Telugu Tamil everything is there English न किन्तु तत्र सुमा भगिन्या पृष्टं किञ्चित् भिन्नप्रकारकं स्यात् एकैकस्यापि तत्र अन्वयः इत्युक्ते अन्वयः पदच्छेदः अपि च एकैकस्यापि समस्तपदस्य विग्रहवाक्यम् इत्येवं रीत्या विग्रहवाक्यं नास्ति विग्रहवाक्यं नास्ति अस्तु तत्र कीदृशम् इति पश्यामः भवती प्रेषयतु कन्नडभाषायाम् अस्ति चेदपि चिन्ता नास्ति प्रेषयतु एकवारं पश्यामः अस्तु अस्तु महोदय धन्यवादः तर्हि शान्तिमन्त्रम् उक्त्वा अहं समापयामि एतत् सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शान्तिः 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 धन्यवादः शुभरात्रिः धन्यवादः महोदय धन्यवादः महोदय धन्यवादः राम राम धन्यवादः महोदय राम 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 राम